देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकम्परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमस्तशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजेवू शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजेव भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थिरं समस्तलोकविग्रहम् निक्वणन्मनोज हेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गनिर्मलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रपाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टुदैवतं निरञ्जनम् मृत्युदर्पनाशकं करलदंष्ट्रभूषणं काशिकापुरादिनाथकालभैरवं भजेव हट्टहासभिन्नपद्मजाण्डकोशसन्ततिं mm -hmm. दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुरादिनाथकालभैरवं भजेव भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासिलोकपुण्यपाशोधकं विभुम् नीतिमार्गकोविदं पुरातनं जगत्पतिं। काशिकापुराधिनाथकालभैरवं काशिका पुरा कालभैरवं कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधकं विचित्रपुण्यवर्धनम् पुण्यवर्धनम् शोकमोहलोभदैन्यकोपतापनाशकं तरे प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् श्रीमच्छङ्कराचार्यविरचितं श्रीकालभैरवाष्टकं सम्पूर्णम्